इति श्रीचन्द्रकवचम्। अस्य श्रीचन्द्रकवचस्तोत्रमहामन्त्रस्य गौतमः ऋषिः गायत्रीछन्दः सोमो देवता रम्बीजं शं शक्तिः ॐ कीलकं मम सोमग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। वां अङ्गुष्ठोभ्यां नमः, वीं तर्जनीभ्यां नमः, पूं मध्यमाभ्यां नमः, वाईं अनामिकाभ्यां नमः, ॐ कनिष्ठिकाभ्यां नमः, वः करतलकरपृष्ठाभ्यां नमः। एवं हृदयादिन्यासः भूर्भुवः स्वरोमिति दिग्बन्धः ध्यानम्। सोमं द्विभुजपद्मं शुक्लाम्बरधं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेतास्वरधामारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्यञ्च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा। शशी पातु शिरोदेशे पालं पातु कलानिधिः चक्षुषी चन्द्रमाहु पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दौ पातु सुधात्मकः ऊरु मैत्रीनिधिः पातु मज्जं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु शशन्धरः मृगाङ्गो जानुनी पातु जङ्गे पात्वा मृताब्धिजः पौदो हि हिमकराः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेच्छ शृणु याध्वापि सर्वत्र विजयी भवेत् इति श्री ब्रह्मवैवर्ते महापुराणे दक्षिणखण्डे चन्द्रकवचः। ॐ पद्मध्वजाय विद्महे हेमरूपाय धीमहि तन्नो सोमः प्रचोदयात्। ॐ क्षीरपुत्राय विद्महे अमृताय धीमहि तन्नो चन्द्रः प्रचोदयात्। ॐ सुधाकराय विद्महे महाओषधीशाय धीमहि तन्नो सोमः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिं चराय धीमहि तन्नः चन्द्रः प्रचोदयात्। हरिः ओम्। ॐ आपोहिष्ठा मायो भुवस्तन ऊर्जददातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमाम ओ यस्य क्षयाय जिन्वध आपो जनयदाचनः शं नो देवीरभीष्टय आपो भवन्तु पीतये शं योरभि श्रवन्तु नः। ॐ शान्ति शान्ति शान्तिः इति मार्जनमन्त्रः। ऋग्वेद दशमोऽध्यायः नवम मन्त्रोच्चारणः। हरिः ओम्।